మహాశివరాత్రి శుభాకాంక్షలు శివ అష్టోత్తర శతనామావళిని ఇప్పుడు చెప్పుకుంటాం నాతో పాటు మీరు కూడా చెప్పండి శివ అష్టోత్తర శతనామావళి ॐ शिवाय नमः ॐ महेश्वराय नमः ॐ शम्भवे नमः ॐ पिनाकिने नमः ॐ शशिशेखराय नमः ॐ वामदेवाय नमः ॐ विरूपाक्षाय नमः ॐ कपर्दिने नमः ॐ नीललोहिताय नमः ॐ शङ्कराय नमः ॐ शूलपाणये नमः ॐ खट्वाङ्गिने नमः ॐ विष्णुवल्लभाय नमः ॐ सिपिविष्ठाय नमः अम्बिकानाथाय नमः ॐ श्रीकण्ठाय नमः ॐ भक्तवत्सलाय नमः ॐ भवाय नमः ॐ सर्वाय नमः ॐ त्रिलोकेशाय नमः ॐ शितिकण्ठाय नमः ॐ शिवाप्रियाय नमः ॐ उग्राय नमः ॐ कपालिने नमः ॐ कौमारये नमः ॐ कौमारये नमः ॐ अन्धकासुरसूदनाय नमः ॐ गङ्गाधराय नमः ॐ ललाटाक्षाय नमः ॐ कालकालाय नमः कृपानिधये नमः ॐ भीमाय नमः ॐ परशुहस्ताय नमः ॐ मृगपाणये नमः ॐ जटाधराय नमः ॐ कैलासवासिने नमः ॐ कवचिने नमः ॐ कठोराय नमः ॐ त्रिपुरान्तकाय नमः ॐ वृषाङ्काय नमः वृषभारूढाय नमः ॐ भस्मोद्धूलितविग्रहाय नमः ॐ सामप्रियाय नमः ॐ स्वरमयाय नमः ैमूर्तये नमः ॐ मनीश्वराय नमः ॐ सर्वज्ञाय नमः ॐ परमात्मने नमः ॐ सोमसूर्याग्निलोचनाय नमः ॐ हविषे नमः ॐ यज्ञमयाय नमः ॐ सोमाय नमः ॐ पञ्चवक्त्राय नमः ॐ सदाशिवाय नमः ॐ विश्वेश्वराय नमः ॐ वीरभद्राय नमः ॐ गणनाथाय नमः ॐ प्रजापतये नमः ॐ हिरण्यरेतसे नमः ॐ दुर्दर्शाय नमः गिरीशाय नमः ॐ गिरीशाय नमः ॐ अनघाय नमः ॐ भुजङ्गभूषणाय नमः भर्गाय नमः ॐ गिरिधन्विने नमः ॐ गिरिप्रियाय नमः ॐ कृत्तिवासे नमः ॐ पुरारातये नमः ॐ भगवते नमः प्रमदाधिपाय नमः ॐ मृत्युञ्जयाय नमः ॐ सूक्ष्मतनवे नमः ॐ जगद्व्यापिने नमः ॐ जगद्गुरवे नमः ॐ व्योमकेशाय नमः ॐ महासेनजनकाय नमः ॐ चारुविक्रमाय नमः ॐ रुय नमः ॐ भूतपतये नमः ॐ स्ताणवे नमः र्भुज्ञाय नमः ॐ दिगम्बराय नमः ॐ अष्टमूर्तये नमः ॐ अनेकात्मने नमः ॐ स्वात् फिकाय नमः ॐ शुद्धविग्रहाय नमः ॐ शाश्वताय नमः ॐ खण्डपर ॐ खण्डपरशवे नमः ॐ अजाय नमः ॐ पाशविमोचकाय नमः ॐ मृडाय नमः ॐ पशुपतये नमः ॐ देवाय नमः ॐ महादेवाय नमः ॐ अव्ययाय नमः ॐ हरये नमः पूषदन्तभिदे नमः ॐ अव्यग्राय नमः ॐ दक्षत्वराहराय नमः ॐ हराय नमः ॐ भगनेत्रभिदे नमः ॐ अव्यक्ताय नमः ॐ सहस्राक्षाय नमः ओम सहस्रपदे नमः ॐ अपवर्गप्रदाय नमः ॐ अनन्ताय नमः ॐ तारकाय नमः ॐ परमेश्वराय नमः ఇక్కడితో నూట ఎనిమిది శివనామాలు పూర్తయ్యాయి మళ్ళీ ఒకసారి చదువుతాను వినండి నాతో పాటు మీరు కూడా చెప్పండి ఓం శివాయ నమేశ్వరాయ నమ शम्भवे नमः ॐ पिनाकिने नमः ॐ शशिशेखराय नमः ॐ वामदेवाय नमः ॐ विरूपाक्षाय नमः ॐ कपर्दिने नमः ॐ नीललोहिताय नमः ॐ शङ्कराय नमः ॐ शूलपानये नमः ॐ खट्वाङ्गिने नमः ॐ विष्णुवल्लभाय नमः ॐ सिपिविष्ठाय नमः ॐ अम्बिकानाथाय नमः ॐ श्रीकण्ठाय नमः ॐ भक्तवत्सलाय नमः ॐ भवाय नमः ॐ शर्वाय नमः ॐ त्रिलोकेशाय नमः कण्ठाय नमः ॐ शिवाप्रियाय नमः ॐ उग्राय नमः ॐ कपालिने नमः ॐ कौमारये नमः ॐ अन्धकासुरसूदनाय नमः गङ्गाधराय नमः ॐ ललाटाक्षाय नमः ॐ कालकालाय नमः ॐ कृपानिधये नमः ॐ भीमाय नमः ॐ परशुहस्ताय नमः ॐ मृगपाणये नमः ॐ जटाधराय नमः ॐ कैलासवासिने नमः ॐ कवचिने नमः ॐ कठोराय नमः त्रिपुरान्तकाय नमः ॐ वृषाङ्काय नमः ॐ वृषभारुढाय नमः ॐ भस्मोद्धूलितविग्रहाय नमः ॐ सामप्रियाय नमः ॐ स्वरमयाय नमः ॐ त्रैमूर्तये नमः ॐ अनीश्वराय नमः ॐ सर्वज्ञाय नमः ॐ परमात्मने नमः सूर्याग्निलोचनाय नमः ॐ हविषे नमः ॐ यज्ञमयाय नमः ॐ सोमाय नमः ॐ पञ्चवक्त्राय नमः ॐ सदाशिवाय नमः ॐ विश्वेश्वराय नमः ॐ वीरभद्राय नमः ॐ गणनाथाय नमः ॐ प्रजापतये नमः ॐ हिरण्यरेतसे नमः ॐ दुर्धर्षाय नमः ॐ गिरीशाय नमः ॐ गिरिशाय नमः ॐ गिरिशा अनघाय नमः ॐ भुजङ्गभूषणाय नमः ॐ भर्गाय नमः ॐ गिरिधन्विने नमः ॐ गिरिप्रियाय नमः ॐ कृत्तिवासे नमः ॐ पुरारातये नमः ॐ भगवते नमः ॐ प्रमदाधिपाय नमः ॐ मृत्युञ्जयाय नमः ॐ सूक्ष्मतनवे नमः ॐ जगद्व्यापिने नमः ॐ जगदुर्गवे नमः ॐ व्योमकेशाय नमः ॐ महासेनजनकाय नमः ॐ चारुविक्रमाय नमः ॐ रुद्राय नमः ॐ भूतपतये नमः ॐ स्थाणवे नमः ॐ अहिर्बुद्न्याय नमः ॐ दिगम्बराय नमः ॐ अष्टमूर्तये नमः ॐ अनेकात्मने नमः ॐ सात्विकाय नमः ॐ शुद्धविग्रहाय नमः ॐ शाश्वताय नमः ॐ खण्डपरसवे नमः ॐ अजाय नमः ॐ पाशविमोचकाय नमः ॐ मृडाय नमः ॐ पशुपतये नमः ॐ देवाय नमः ॐ महादेवाय नमः ॐ अव्ययाय नमः ॐ हरये नमः ॐ पूषदन्तभिदे नमः ॐ अव्यग्राय नमः ॐ दक्षद्वरहराय नमः ॐ हराय नमः भगनेत्रभिदे नमः ॐ अव्यक्ताय नमः ॐ सहस्राक्षाय नमः ॐ सहस्रपदे नमः ॐ अपवर्गप्रदाय नमः ॐ अनन्ताय नमः ఓం తారకాయ నమ పరమేశ్వరాయ నమ ఇవి నూట ఎనిమిది శివ అష్టోత్తర నామావళి మిత్రులందరూ కూడా నేను చెప్పినట్టుగా మళ్ళీ ఈ వీడియోను చూసి రిపీట్ చేయండి శివుని యొక్క కృపకు పాత్రలు అవ్వండి మీ అందరికీ మరొక్కసారి మహాశివరాత్రి శుభాకాంక్షలు మిత్రులారా లైవ్లో లైవ్లోకి వచ్చి వీక్షించినటువంటి వాళ్ళకు విన్నటువంటి వాళ్ళకు అదేవిధంగా ఆ శివుని ప్రార్థించినటువంటి వాళ్లకు మీకు ప్రత్యేక ధన్యవాదాలు ఆ శివుని ఆశిష్యులు మీ అందరిపైన ఉండాలని నేను మనస్ఫూర్తిగా కోరుకుంటున్నాను మిత్రులారా ప్రతి ఒక్కరికి ఈ వీడియోను ఈ లైవ్ వీడియోను షేర్ చేయండి ప్రతి ఒక్కరూ ఈ వీడియోను లైక్ చేయండి మిత్రులారా శివుని యొక్క కృపకు పాత్రులవండి అవ్వండి ధన్యవాదాలు